శ్రీ దుర్గా సప్తశతి పదకొండవ అధ్యాయం శ్రీ దుర్గా దేవిని స్థుతించుట దేవి దేవతలకు వరమిచ్చుట ధ్యానం ఓం బాళర విద్యుతిమిందుకిరీటాం తుంగకున్నయనత్రయక్ स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीं ॐ ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्रासुरा वह्निपुरोगमास्तां कात्यायनीन्तुष्टूरिष्टाभाद्विकाशिवक्त्राब्ज विकाशिताशाः देवि प्रपन्नार्तिहरे प्रसीद प्रसीदविश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवि चराचरस्य आधारभूता जगतस्त्वमेकामहीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयैतदाप्यायते कृत्स्नमलङ्घ्यवीर्ये त्वं वैष्णवीशक्तिरनं तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि भेदास्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत्का ते स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुतास्तुत एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणी नमोऽस्तु ते कलाकाष्ठादिरूपेण परिणामप्रदायिनि विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तु ते, ते, ते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोऽस्तु ते शरणागत दीनात्तपरित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणि नमोऽस्तु ते हंसयुक्तविमानस्थे ब्रह्माणिरूपधारिणि कौशाम्बहक्षरिके देवि नारायणि नमोऽस्तु ते त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरीस्वरूपेण नारायणि नमोऽस्तु ते मयूरकुक्कुटवृते महाशक्तिधरे नखे कौमारीरूपसंस्थाने नारायणि नमोऽस्तु ते परमायुधे। प्रसीद नारायणि नमोऽस्तु ते गृहीतो ग्रमः चक्रे दंष्ट्रोद्धृतवसुन्धरे वराहरूपि निशिवे नारायणि नमोऽस्तु ते नृसिंहरूपेणोऽग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तु ते महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्रि नारायणि नमोऽस्तु ते शिवदूतीस्वरूपेण हतदैत्यमहाबले घोररूपे महारापे नारायणि नमोऽस्तु ते दंष्ट्राकरालवदने शिरोमादाविभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तु ते लक्ष्मिलज्जे महाविद्ये श्रद्धे पुष्टिस्वधे ध्रुवे महारात्रि महाविद्ये नारायणि नमोऽस्तु ते मेधे सरस्वति वरे भूतिबाभ्रवितामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तु ते एतत्ते वदनं सौम्यल्लोचनत्रयभूषितम् पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तु ते ज्वालाकरालमत्युग्रमशेषासुरसूदनम् त्रिशूरम् पातु नो भीतेर्भद्रकाली नमोऽस्तु ते खिनस्ति दैत्यतेजांसि स्वनेनापूर्यया जगत् सा घण्टा पातु नो देवी पापेभ्यो नः सुतानि वा करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वान्नता वयम् रोगानशेषानपहंसितुष्टा रुष्टातु कामान् सकलानभीष्टान् त्वामा त्वामाश्रितानान्न विपन्नराणान् त्वामाश्रिता ह्याश्रयतां प्रयान्ति ये तत्कृतै यत्कदनं त्वयाद्यद्धर्मद्विषान् देवि महासुराणाम् रूपैरनेकैर्बहुधात्ममूर्तिं तत्र तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु चकात्वदन्या ममत्वगर्तेति महान्धकारे विभ्रामयत्येत दतीव विश्वम् रक्षांसि यत्रोग्रविशाश्च नागा यत्रारयोदस्युबलानि यत्र दावानलो यत्र तथाब्धिमध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरित्वं परिपासि विश्वं विश्वात्मिका धारयसीति विश्वम् विश्वेसवन्ध्या भवती भवन्ति विश्वाश्रया मे त्वयि भक्तिनम्राः देवि प्रसीदपरिपालय नोरिभीतेर्नित्यै वदाधधुनैव सद्यः पापानि सर्वजगतां प्रशमन्नयाशु उत्पातपाकजनितांश्च महोपसर्गान् प्रणतानां प्रसीदत्वं देवि विश्वार्तिहारिणि त्रैलोक्यवासिनामीत्ये लोकानां वरदा भव वरदाहं सुरगणा वरै यन्मनसेच्छथ तं वृणुध्वं प्रयच्छामि जगतामुपकारकम् देवावूचुः सर्वा बाधाप्रशमनन्त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् देव्युवाच वैवस्वतेन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नासयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेणारूपेण पृथिवीतले अवतीर्यहनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिनीकुसुमोपमाः ततो मान्देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्या मनावृष्ट्या मनं भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययोनिजा शतशतेन नेत्राणान् निरीक्षिष्यामि यन्मुनीन् कीर्तयिष्यन्ति मनुजा शताक्षीमिति मान्ततः ततोऽहमखिलल्लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराशाकैरावृष्टेः प्राणधारकैः शाकम्भरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहै यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनान्त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा महाबाधां करिष्यति तदाहं भ्रामरन् रूपं कृत्वा सङ्ख्येय त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम् भ्रामरीति च माल्लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोक्ता भविष्यति तदा तदावतीर्याहङ्करिष्याम्यरिसङ्क्षयम् ॐ श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवीमाहात्म्ये तुतिर्नाम एकादशः